श्रीगुरुभ्यो नमः हरिः ॐ श्रीनिवासपरब्रह्मणे नमः श्रीमद्विखनसमहागुरवे नमः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानाम् भयग्रीवमुपास्महे अतः परं प्रवक्ष्यामि आचार्यस्य महात्मनः वैखानसस्य देवर्षेः स्तोत्रपाठमिदम् परम् यः पठेत् शृणुयात् नित्यम् भक्तिश्रद्धासमन्वितम् इह लोके सुखं भुक्त्वा स याति परमां गतिम् ॐ देवराजदयापात्रं धीभक्त्यादिगुणार्णवम् भृग्वादिमुनिभिर्मान्यं वन्दे श्रीविखनो मुनिं श्रीलक्ष्मीवल्लभारम्भाम् विखनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरं वन्दे विखनसंसाक्षात् धातृमूर्तिं ऋषिं परम् भृग्वादिमुनिस्रस्तारम् सूत्ररत्नप्रवर्तकम् नारायणः पितायस्या यस्या माता हरिप्रिया भृग्वादिमुनयः पुत्रा तस्मै विखनसे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीविखनसे नमः श्रुतिस्मृतिनदीपूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्त्युदकं शुद्धं वन्दे श्रीविखनोर्णवम् श्रवणे श्रावणे शुक्लपूर्णिमा सोमवासरे सिंहलग्ने च संयुक्ते भजेनैमिषमागतम् नारायणस्य यस्यात्मा